కూర్చోండి పట్టండి नमस्ते स्वायुधाय नामदाय विष्णवे प्राप्यामते नमो बाहुभ्यामते वरदे धर्मणेन्द्र स्वाननक्तविश्वदः लोयकदिस्वरे अस्मिन् दिने नमस्ते भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हिरण्यवाहवे श्रीनागेन्द्राय नमो नमः। क्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। षट्विंशराय देवदेवतीनां पतये नमो नमः। बपुरुषाय व्याधिनीनां पतये नमो नमः। हरिकेशाय भवेदने पुत्राणां पतये नमो नमः। भवसेते जगतां पतये नमो नमः। रुद्राय तथाग्ने क्षेत्राणां पतये नमो नमः। श्रुताय हन्त्याय वनानां पतये नमो नमः। रोहिताय सपतये वृक्षाणां पतये नमो नमः। मंत्रदेवान्याय वृक्षाणां पतये नमो नमः। बुद्धिये वायुस्वर औषधीनां पतये नमो नमः। उच्चैर्घोषाय पतये पत्नीनां पतये नमो नमः। कृष्णवीराय पतये शुक्राणां पतये नमो नमः। नमः सहमानाय व्याधिनां व्याधीनां पतये नमो नमः। वायुस्थितिने सेनानां पतये नमो नमः। सिंहनगरस्कराणां पतये नमो नमः। सायुनां पतये नमो नमः। केरवे वर्जला याज्ञानां पतये नमो नमः। सुकामित्रो जिगागुं सभ्यो उष्णतां पतये नमो नमः। श्मच्छोरक्तिरभ्यः प्रकृन्दानां पतये नमो नमः। श्रीनिलिङ्गराय वृत्यानां पतये नमो नमः। शुभञ्जो धन्वादिभ्यः नमो नमः। धन्वानेभ्यः प्रतिदधानेभ्यः नमो नमः। आयुध्यस्य सूर्यस्य नमो नमः। सत्यो विद्यस्य नमो नमः। आसीनेभ्यः यानेभ्यः नमो नमः। स्वभ्यो जागृत्यस्य नमो नमः। सिद्धभ्यो दारुभ्यस्य नमो नमः। सदाभ्यः अवापतिभ्यः नमो नमः। श्रेभ्यो अश्वपतिभ्यः नमः। ओम नमो भवाय च रुद्राय च नमः। शर्वाय च गुरुवय च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः। कवर्धने दुर्गयसाय च नमः। सहस्राक्षाय च शरधन्वने नमो गिरिजाय च श्रीविष्ठाय नमो मेरुष्टमाय जयस्मदे च नमो हरस्वाय वामनाय च नमो प्रभदे तुलसीयसे च नमो बुद्धाय च समृद्धने च नमो क्रियाय च प्रथमाय च नमः। सवेशाय च नमः। शीघ्रियाय च क्रियाय च मूर्त्याय च वस्वन्याय च नमः। सर्वस्याय श्रीत्याय नमो ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय च वरजाय च नमो मध्यमाय च प्रकल्पाय च नमो जगन्याय च
कमलीयाय नमः रोध्याय च मनुष्याय च मोर्याम्याय च क्षयाय च मोर्वत्याय च कल्याय च नमः स्रोत्याय च अवधान्याय च मोहन्याय च कक्षयाय च नमः शवाय च नमः शवाय च अधिशवाय च नमासुचेनाय च सुरगाय च मशूराय च वभिन्दते च उमावर्गणे च उर्गणे च नमोर्गणे च उर्गणे च नमः सुताय च सुतसेनाय च नमो तत्त्वज्याय च अनन्याय च नमो कृष्णवेशाय पुरुषाय च नमो ध्रुवाय च प्रतिहाय च नमो शिशिरे च सर्वते च मस्तिष्णे च वेदाय युद्धे च